दुष्टसङ्गविहारसक्तं शिष्टजनसंयोगविमुखं वेदशोषितकर्मदोरं सर्वभूषण सर्वशायेय गंधर्वभयहर सर्वनाशन कोटि सूर्य सहस्र कोटि चंद्र समावशीकरपाहि सुतं महेशं देववत्सल हृदयतावरसनिवासाय स्वामी भद्रगिरिवराय सर्वमङ्गलं जयाय भगवानि शङ्कराय चन्द्रमौलये कृतान्तये निवारणाय पाहि मङ्गलम् अष्टमूर्तये भुजङ्गहारनटशोभिताय दुष्टदानवान्तकाय शिष्टमङ्गलम् वामदेवाय पंचवदनकमलशोभिताय सोमसूर्याग्निनेत्रशुभगमङ्गलम् भूतनाथमन्त्रकोटपुरजनाश्रिताय गौतमी वीरवासकलयमङ्गलम् देवानि शङ्कराय चन्द्रमौलये कृतान्तये निवारणाय करुणावतारम् सुखावतारम् भुजगेन्द्रहारम् सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि भवं भवानी सहितं नमामि मङ्गलं कोसलेन्द्राय महनीय गुणात्मने चक्रवर्ती सार्वभौमाय मङ्गलं राजा रामचन्द्र भगवान की जय नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो विष्णुः प्रचोदयात् महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् कात्यायनाय विद्महे गणेशाय धीमहि तन्नो दुर्गे प्रचोदयात् दाशरथाय विद्महे सीतावल्लभाय धीमहि तन्नो रामचन्द्रः प्रचोदयात् महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो श्रीरामः प्रचोदयात् ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्मास्पतिर्ब्रह्मणोऽस्पतिर्ब्रह्मास्पतो मे अस्तु सदाशिवो मन्त्रपुष्पाञ्जलिं समर्पयामि अन्यथा शरणं नास्ति त्वमेव धर्मात् तस्मात् कारुण्यभावेन रक्षरक्षरभूत्वः प्रदक्षिण नमस्कारान् समर्पयामि అందరూ అన్నయ్య
यथाशक्ति रामकथा प्रवचन सप्ताह कर्मणि प्रथम दिवसे कृतपूजया भगवान् सर्वात्मकः सर्वं श्री रामचन्द्रः सुप्रीणातु तत्सद्ब्रह्मा